श्रीगुरुभ्यो नमः। हरि ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। ओं लक्ष्मीनारायणाभ्यं नमः। उमाहेश्वराभ्यं नमः। वाणिगर्भाभ्यं नमः। शचीवृन्दाभ्यं नमः। अरण्यवशिष्टाभ्यं नमः। ग्रामदेवताभ्यं नमः। क्षेत्रदेवताभ्यं नमः। कुलदेवताभ्यं नमः। मातृदेवताभ्यं नमः। पितृदेवताभ्यं नमः। आचार्यदेवताभ्यं नमः। अतिदेवताभ्यो नमः। सर्वेभ्यः महाजनेभ्यः सद्गुरुभ्यो नमो नमः। आगमन्तु देवानां हरि ओम्। नेत्राचम्या प्राणनम्याय केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः वामनाय नमः श्रीधराय नमः वृषीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षाय नमः वासुदेवाय नमः ऋद्युम्नाय नमः पुरुषोत्तमाय नमः दक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः उत्तिष्ठन् भूतविशाचाय देवं मार्गे देश ब्रह्मात्रमसमादरं भूहं भुवहं सुवहं महां जनहं तपहां सत्यं मर्गो देवश्रीमहि धियायानपचोदयातो परमेश्वरं शुभे शोभनमूर्तिं सहस्राज्ञाय प्रवृत्तब्रह्मणः श्वेतवराकल्पे वयवसमनोन्दरे कलिगे ब्रह्मादे जुमुद्दीपे भरतवर्षप्रतकन्ये मेरोदक्षिणिभागे श्रीशैलस्य कृष्णागोदावरी मध्ये प्रेयसे अस्मिन् वर्तमान व्यवहारिकसाधनमनेन प्रभवादि परावनां संवत्सरे सप्तमीतो शुभनक्षत्रे शुभकर्णे शुभयोगे वङ्गविशेषविशिष्टायां शुभदितो अस्माकं राष्ट्रगोत्रोऽस्य राजश्रमणामदेस्य धर्मत्तेन लक्ष्मणकुमारस्य कल्याणनामदेस्य धर्मत्तेन रेणुकानामस्य कार्तिकेयनामदेस्य अक्षरगोत्रोऽस्य गंगापत्र नाम देश गोत्रोऽस्य सुप्रस्थ नाम देश द्रौपदी धनलक्ष्मण कुमार हे नाम से गोमती नाम देश टकटल गोत्रोऽस्य चंद्रशेखर ललिता साहित्य विराट नाम देश नाम रसगोत्रोऽस्य उमा साई बाबा सुजाता नाम देश सकुटुम्बानां सह बांधवानां क्षेम स्थैर्य विजय आरोग्य शुद्धत्वं धर्मार्थकं मोक्षाच सिद्धत्वं तद्योग व्यापार सिद्धत्वं नवनाम्या संशोधितम् अग्रलक्ष्मी प्राप्त्यर्थं पुत्रपौत्र गोत्रोऽत्राप्त्यर्थं प्रातःकाले महाकलेर्द पूजनं कलशाराधनं कृत्वा कलशसमुखे विष्णुकण्ठे रुद्रसमाश्रिता मूले मध्यमार्गनास्पदा कुक्षौ सागरा सर्वे सप्तद्वीपा सुन्दरा ऋग्वेदो यजुर्वेदो सामवेदो अरुण गंगे शेता सर्वे कलशं समास्ता गंगे चुम्ने चैवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु आया दत्तक्षद्वारा पूजाद्रव्येण सम्प्रोक्षा पूजाद्रव्येण सम्प्रोक्षा देवं सम्प्रोक्षा आत्मायं सम्प्रोक्षा पवित्रपवित्रो वा सर्वास्त्वं विवाहे पुनरिकाक्षा सभ्यापस्ति पुनरेकाश नमः ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके नमके देवी नारायण नमस्ते महाकाली महालक्ष्मी महासरस्वती नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं पाद्यं समर्पयामि अस्योः अर्घ्यं सर्वमुख्याजं शुद्धगतस्नानं समर्पयामि ममापो इष्टामय भवः स्नानं हरिणाचलेतरः उदयेतरमातरः तस्मान्यप्रश्नानि पुनरापोतनदासनः रावणीमहे गातं विष्णाय गातं विष्णुपदे देवी सत्पुरस्नः सत्यमानसेभ्यः ऊर्ध्वं जगाद्वेषणो अस्तिपदे संवित्पदे ओं शान्ति शान्ति सहस्रदीर्घपुरुषः सहस्राक्षसहस्रभासंस्कृतवृत्त्वा पुरुषदेवेदकं सर्वं यद्भूतं विश्वभव्यमुकामतस्येषामहेदन्नानेतिरोहति एतावनस्य महिमा ततो यागुष्यपुरुषः पादो विश्वाभूतानि त्रिपादस्यामृतं दिवपुरुषः पादस्नेहः भवत्पुनः ततश्वक्रात् शासनाशमिदस्मात् विराजाय विराजो वायुपुरुषः सुजातोच्चरिक्षता मध्यमः यत्पुरुषेण विषादेव यज्ञपतन्वदा वसन्तोऽस्ति कृष्णवर्णां हरिणीं सुवर्णं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महाभागा जातवेदो लक्ष्मीं मनपगामिनी यस्यां मुन्दे रामस्वं पुरुषाणहम् अश्वपूर्वं रतिमध्यम् अस्य नादप्रबोधिनीं स्वयं देवीं अपक्वे श्रीर्मादेवी ज्वलन्तीं तृप्तां कल्पयन्तु पद्मे सदां पद्मवर्णां तां यपोपक्वे चन्द्रां प्रभासां निष्ठायन्ति श्रीं लोके देवष्टं धारान्तां पद्मीं प्रपद्ये लक्ष्मीं आयतवर्णे रक्तो यादव वनस्पतिक्षवृक्षोर्विवाहातस्य फलान्तसान्तमायान्तर्बाह्य लक्ष्मीं ीर्घशमेन सह पुष्टांगरेशनमेश्वरीं सर्वदेवानां प्रभासां प्रियं लोके देवोत्तमधारन्तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीनाथविवाहातस्य फलान्तसान्तमायान्तर्बाह्य ीर्घशमेन सह कालिर्भूतरत्नाश्रे केतुं नाथमे महाकाली महालक्ष्मी महासरस्वती नमः
महाकाली महालक्ष्मी महाकाल देवताभ्यः नमः गन्धं कल्याणं गन्धद्वारं पुरावृष्टहंकरेश्वरीं सर्वदेवानां तामेव तामेपोपक्वेस्यं शान्ताकारं जगशयनं पद्मनाभं सुरेशं स्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमनीयगुरुध्यानगम्यं वन्दे विष्णुं भोवयहरं सर्वलोकैकनाथं नारायणज्ञे वासुदेवमेन्दनो विष्णुप्रचोदयात् महाकाली महालक्ष्मी महासरस्वत्यै नमः परमेश्वराय नमः गन्धं परिकल्पयामि महाकालदेवताभ्यो नमः दिव्यहरिद्रां समर्पयामि गन्धं परिकल्पयामि गन्धद्वारं दरादर्शम् इत्थपुष्टां करेशनमेश्वरीं सर्वभूतानां तामेपोपक्वेस्यं गन्धं परिकल्पयामि गन्धं परिकल्पयामि पुष्पैः पूजयामि योपां पुष्पं वेद पुष्पं पुष्पं भवति चन्द्रमानां पुष्पं पुष्पवान् प्रजावान् पुष्पं भवति पुष्पैः पूजयामि महाकालदेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पं समर्पयामि योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पं भवति चन्द्रमानां पुष्पं प्रजावान् पुष्पं भवति पुष्पैः पूजयामि महाकाली महालक्ष्मी महासरस्वती नानाविधपरिमलपत्रपुष्पं समर्पयामि अथ महाकालदेवताभ्यो नमो नमः यदि कुङ्कुमार्चनं च करिष्ये रेण्डकुलगोत्रभवस्य शिवप्रसादनामधेस्य धर्मतीर्थलक्ष्मणसुभासलह्रीनामस्य गोमतीनामधेस्य टङ्गुटलगोत्रभवस्य चन्द्रशेखरललितादामोदरपद्मासायि प्रयत्नामधेस्य विष्णुगोत्रभवस्य जयलक्ष्मीनामधेस्य कार्तिकसन्नामधेस्य नागज्योतिनामधेस्य मालिकोत्रभवस्य विजयबल्लूरसिंह प्रीतिनामधेस्य यल्नामरसुगोत्रभवस्य सुजाता उमा साईबाबा नन्दिनी नामधेस्य चन्नबन्धनगोत्रभवस्य वर्धन्नामधेस्य सह कुटुम्बानां सह बान्धवानां क्षेमस्थैर्य धैर्य विजयाभयाय आरोग्यशुद्ध्यर्थं धर्मार्थमोक्षार्थं तद्योग व्यापार सिद्ध्यर्थं धनधान्यासं सिद्ध्यर्थं अखण्डलक्ष्मीं प्राप्त्यर्थं पुत्रपौत्र गोत्रगोत्राभ्यर्थं प्रापकाले महाकालदेवता कुङ्कुमार्चनं च करिष्ये महाकालदेवताभ्यो नमो नमः दुर्गाय नमः शिवाय नमः लक्ष्मीमहागौराय नमः चण्डिकाय नमः सर्वज्ञानाय नमः सर्वलोकेश्वराय नमः सर्वकर्मफलप्रदाय नमः सर्वतीर्थाय नमः पुण्याय नमः देवे नमः निर्विघ्नाय नमः निरङ्कारभान्याय नमः देवताय नमः पार्वत्याय नमः देवमात्राय नमः वनिष्ठाय नमः विन्ध्यवासिने नमः देवते नमः मातृगुणस्वाय नमः कामक्षाय नमः कामसस्याय नमः कामक्रोधाय नमः शङ्करे शम्भवे शान्ताय नमः भूमिष्ठाय शास्त्रनित्याय नमः शुभाय नमः शुभ्रं भारते ब्रह्मरामे कल्पे नित्यं ब्राह्मणे नारण्ये रौद्रं ज्येष्ठमिन्द्रमोहिताय शुभाय नमः शुभ्राय नमः सूक्ष्मं मात्राय निरासंरूपेण नमः नित्याय नमः हरे नमः परे नमः नन्दाय नमः सत्यां दुर्लभरूपिणे नमः सरस्वत्यै नमः सर्वाभिष्टफलप्रदाय नमः तत्सत् दीर्घाष्टोत्तर चित्रं पूजां समर्पयामि दुर्गादेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पं सर्वं महाकाली महालक्ष्मी महासरस्वत्यै नमः परिमल धूपम् आग्रापयामि महाकालदेवताभ्यो नमः परिमलधूपम् आग्रापयामि
స్థాపయామి దీపం దర్శయామి ఆచమనీయం సమర్పయామి. నీరాజనం